ॐ अथ श्री सूर्यमण्डलस्तोत्रम्। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं देवमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं देवगणैः सुपूजितं विप्रस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदेव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं व्याधिविनाशदक्षं यद्यज्ञजुषामसु सम्प्रदीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिषकुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलया प्रगल्भा। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलया प्रगल्भम्। यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम्। यनमण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यम्।
यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे श्रीसूर्यमण्डलस्तोत्रं सम्पूर्णम्।